शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्रध्या पारिषद्या परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं सुवन्तकं कमर्चन्तः प्राप्नुयुर्मानवः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चाच्यं नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो यः पिता यतः सर्वाणि भूतानि आदियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुं तदा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्तद्देवि नियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुं छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दनस्रष्टेति शक्तिः उद्भवक्षोभनो देवीति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकं शाग्नदन्वा गदाधर इत्यस्त्रं रदाङ्गपाणिरक्षोभ्यो इति नेत्रं त्रिसामः सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णु प्रीत्यर्थे श्रीसहस्रनामस्तोत्रपारायण विनियोगः। ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमन्विलसत्सैकते मौक्तिकानां माला क्लुप्तासनस्तस्फटिकमणिनिभै मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविचैतैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनडनगदा शङ्गपाणिर्मुकुन्दः
भूपादो यस्य नाभिविदयसुरनिलचन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोज्झोर्मुखमपि दहनो यस्य वास्तेऽहमब्धिः अन्तःसं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिरुज्जानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकयताक्षं विष्णुं वन्दे सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकयताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकीरीटकुण्डलं सपीतवस्त्रं सरसिरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यं सहितं कृष्णमाश्रये विश्वं विष्णुं वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमाङ्गतिः अव्यया पुरुषसाक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्ताह्नूभूतादिर्निधिरव्ययः सम्भवो भावना भर्ता प्रभुः प्रभुरीश्वरः शम्भुरादिच्छा पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्तष्टा स्तविष्टस्तविरो ध्रुवः अग्रह्य शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभूतात्रिककुद्दामा पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेतः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अज सर्वेश्वर सिद्धः सिद्धि सर्वादिरच्युतः रुषा कपिरमेयात्मा सर्वयोगाविनिस्तृतः वसुर्वसुमना सत्य समात्मा संमितः समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रू विश्वयोनि शुचिस्रवाः अमृत शाश्वतस्थाणु वरारोहो महातपाः सर्वगा सर्वविद्भानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षो दर्भाध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्दष्टः चतुर्भुजः भ्राजिष्णो भोजनं भोक्ता सहिष्णो जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनप्रांशु अमोघा शुचिरूर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः बीजो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महाचाहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाजुतिः अनिर्देश वपु श्रीमान् अमेयात्मा महादृदृक् महेश्वासो महीभर्ता श्रीनिवासा सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपन्नो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहा सन्धाता सन्धिमान् स्थिरः शनाशासा विसृतात्मा सुरारिः
गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृता संप्रमर्दनः अह संवर्तको वह्नि अनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग्विक्षभुग्विभुः सत्कप्ता सत्कृतिः साधु जघ्निर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टा शिष्टकृच्युचिः सिद्धार्था सिद्धसंकल्पः सिद्धिदा सिद्धिसाधनः वृषा हि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानच्च विविक्ता श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्ठा प्रकाशनः ओजस्तेजो ज्युतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्र चन्द्रांशुर्भास्करज्युतिः अमृतांशुद्भवो भानु शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कन्ता कामः कामप्रदः प्रभुः युगादिकृज्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपच्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्ठः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदितप्राणः प्राणदो वासवानुजः अपारं निधिरधिष्ठानमप्रमत्थः प्रतिष्ठितः स्कन्धः स्कन्धधरो दुर्यो वरदो वायुवाहनः बृहद्भानु आदिदेवः पुरन्दरः अशोकस्तारणस्तार शूरशौरिजनेश्वरः अनुकूला शतावर्थः पद्मी पद्मनिवेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भशरीरभृत् महद्दीरुद्धो रुद्धात्मा महाक्षो गरुडध्वजः अतुलशरवो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानामिताशनः उद्भवक्षोभनो देवा श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परद्धि परमस्पष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदप्रणवप्रुदुः हिरण्यगर्भो शत्रुघ्नो व्याप्तो वायुरधोक्षजः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरणस्थाणु प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्ठो भूधर्मयूपो महामकः नक्षत्रनेमि नक्षत्री क्षमक्षामसमीहनः यज्ञयुज्यो महेज्यच्च क्रतुस्सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृतः सुमुखः सूक्ष्म सुघोषः सुकृतः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमि स्वस्थस्व सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृक्ता कपीन्द्रो भूरिदक्षिणः सोमपामुतपुस्सोमा पुरजित्पुरसत्तमः विनयो जय सत्यसन्धो दाशार्हा सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोक्तकः अजो महायो स्वाभाव्यो जिता मित्रा प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः
त्रिपदास्त्रिशाजक्षा महाशृङ्गा कृतान्तकृतु महावराहो गोविन्दा सुषेणा कनकाङ्गदी चक्रगदाधरः स्वाङ्गोजिता कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिराहिच्च सहिष्णुर्गतिसत्तमः सुधन्वा कण्डपरिषु दारुणो द्रविणप्रदः दिवसृक् सर्वदृक्वासो वाचस्पतिरयो निजः सामगः साम निर्वाणं भेषजम्भिषक् सन्न्यासकृच्छमशान्तो निश्चशान्तिपरायणं शुभाङ्गा शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः मूर्तार्था संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमताम्बरः श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षशृङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिं छिन्न संशयः उदीर्णा सर्वतच्चक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूति विशोकाशोकनाशनः अर्चिष्मानच्युतकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशः वपो विष्णो वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतु महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रिया स्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवा तीर्थकरो वसुरेता वसुप्रदः वासुदेवो वसुमना हविः सद्गते सत्कृते सद्धा सद्भूते सत्परायणः शूरसेनो यदुश्रेष्ठा सन्निवासा सुयामुनः भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दुर्तो दुर्धरो धापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्तिशताननः एको नैकस्तवकिं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमशून्यो घृताशीरचलच्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजोधन्यः सत्यमेधाधरधरः तेजो रुषो ज्युतिधरः शर्वशस्त्रमृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहुः चतुर्व्यूहा चतुर्गतिः चतुरात्मा चतुर्भावा चतुर्वेदा विरेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतं तु वर्धनः इन्द्रकर्मा कृतकर्मा सुन्दर सुन्दो रत्ननाभा सुलोचनः अर्को वाजन शृङ्गी जयन्ता सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागेश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमदः कुन्दर कुन्दः पर्जन्यः पावनो निलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रोधो दुम्बरो स्वस्थः चाणूरान्ध्रनिषूदनः सहस्राक्षी सप्तजिह्वा स्वस्तैदा सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयकृद्भयनाशनः अनद्बृहत्स्थूलो गुणभृन्निर्गुणो महान् अधृतः सधृतः स्वांशः प्राग्वंशो वंशवर्धनः
భారభృత్కతితో యోగి యోగీశా సర్వకామదః ఆశ్రమశ్రమణక్షామः సుపన్నో వాయువాహనः ధనుర్ధరో ధనుర్వేదో దండో దమయితాదమः అపరాజిత సర్వసహో నయమో యమః సత్వవాన్ సాత్విక సత్య సత్యధర్మపరాయణः అభిప్రాయ ప్రియార్హోర్హ ప్రియకృత్ప్రీతివర్ధనः విహాయ సగతి జ్యోతి సురిచిహుతభుగ్విభుః రవిర్విలోచన సూర్యः సవితా రవిలోచనः అనంతో హుతబుద్భోక్తా సుఖదో నైకజోగ్రజः అనిర్విణ్ణ సదామర్షి లోకాధిష్టానమద్భుతः సనత్సనాతనతమః కపిలः కపిరవ్యయः స్వస్తిద స్వస్తితి స్వస్తి స్వస్తిభుక్ స్వస్తి దక్షిణः అరౌద్రకుండలీ చక్రీ విక్రమ్యూర్జిత శాసనः శబ్దాదిగా శబ్దసః శిశిర శర్వరీకరः అక్రూరాపేశలో దక్షో దక్షిణ క్షమిణాంబరः విద్వత్తమో వీతభయా పుణ్యశ్రవణకీర్తనः ఉత్తారణో దుష్కృతిः పుణ్యో దుస్వప్ననాశనः వీరः రక్షణ సంతో జీవన పర్యవస్థితः అనంతరూపోనంతశ్రీ జితుర్మన్యుద్భయాపహ చతురస్రో గభీరాత్మా విదిశో వ్యాదిశో దిశः అనాదిర్భూద్భువో లక్ష్మీ సువీరో రుచిరాంగదः జననో జన్మాది భీమో భీమపరాక్రమः ఆధారనిలయో దాతా పుష్పహాసా ప్రజాగరः ఊర్ధ్వగా సత్పదాచారः ప్రాణదః ప్రణవప్పణः ప్రమాణం ప్రాణనిలయ ప్రాణభృత్ ప్రాణజీవనः తత్వం తత్వవిదేకాత్మా జన్మ మృత్యుజరాదిగः భూద్భువా స్వస్తరుస్తారः సవితా ప్రపితామహः యజ్ఞో యజ్ఞపతి యజ్వా యజ్ఞాంగో యజ్ఞవాహనः యజ్ఞభృత్ యజ్ఞకృత్ యజ్ఞి యజ్ఞభుక్ యజ్ఞసాధనः యజ్ఞాంతకృత్ యజ్ఞగుహ్యమన్నమన్నాదయేవ చ ఆత్మయోని సయంజాతో వైఖాన సామగాయనः దేవకీ నందన స్రష్ట క్షితీష పాపనాశనः శంఖబృన్నందకీ చక్రీషాగ్నధన్వా గదాధరः రథాంగపాణిరక్షోభ్య సర్వప్రాణాయుధः శ్రీ సర్వప్రాణాయుధో నమ ఇతి వనమాలి గదీశాంగి శంఖీ చక్రీ చ నందకీ శ్రీమన్నారాయణో విష్ణుర్వాసుదేవోభిరక్షతు వనమాలి గదీశాంగి శంఖీ చక్రీ చ నందకీ శ్రీమన్నారాయణో విష్ణుర్వాసుదేవోభిరక్షతు మలి గదీశాంగి చంకీ చక్రీ చ నందకీ శ్రీమన్నారాయణో విష్ణుర్వాసుదేవోభిరక్షతు ఇదం కీర్తనీయస్య కేశవస్య మహాత్మనః నామ్నాం సహస్రం దివ్యానాం అశేషేణ ప్రకీర్తితం య ఇదం శృణ్యాన్ నిత్యం యచ్చాపి పరికీర్తయేత్ నాశుభం ప్రాప్నుయాత్ కించిత్ సోముత్రేహ చ మానవః వేదాంతగో బ్రాహ్మణక్షత్రియో విజయీ భవేత్ వైశ్యోధన సమృద్ధ స్యాత్ శూద్ర సుఖమవాప్నుయాత్ ధర్మార్థి ప్రాప్నుయాత్ ధర్మ అర్థార్థి చాప్నుయాత్మయాత్ కామానవాప్నుయాత్ కామి ప్రజార్థి చాప్నుయాత్ ప్రజాం భక్తిమాన్య సదోద్ధాయ స్తుతిస్కద్దత మానసః సహస్రం వాసుదేవస్య నామ్నామేతత్ ప్రకీర్తయేత్ యశ ప్రాప్నోతి విపులం జ్ఞాతి ప్రాధాన్యమేవ చ అచలాం శ్రియమాప్నోతి శ్రేయ ప్రాప్నోత్యనుత్తమం జయం క్వచిదాప్నోతి వీర్యం తేజచ్చ విందతి భవత్యరోగో జ్యుతిమాన్ బలరూపా గుణాన్వితః రోగాత్తో ముచ్యతే రోగాద్బద్ధో ముచ్యేత బంధనాత్ భయాన్ముచ్యేత భీతస్తు ముచ్యేదాపన్న ఆపదః దుర్గణ్యతి తరత్యాశు పురుషః పురుషోత్తమం సువన్నామ సహస్రేణ నిత్యం భక్తి సమన్వితః వాసుదేవాశ్రయో మర్చో వాసుదేవపరాయణः సర్వపాప విశుద్ధాత్మా యాతి బ్రహ్మ సనాతనం న వాసుదేవ భక్తానామశ్వం విద్యతే క్వచిత్ జన్మ మృత్యు జరా వ్యాధి భయం నైవోపజాయతే
इमं सवमदीयानः श्रद्धा भक्तिसमन्वितः युज्येदात्मा सुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे जौसञ्चन्दार्कनक्षत्रं खं दिशोर्भूर्महोदधिः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससुरासुरगन्धर्वं सयोक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामचारः प्रथमं परिकल्पते प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवः महाभूतानि दातवः जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तदा साख्यं विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुज्ये विषभुगव्ययः इमं स्तवं भगवतो विष्णो व्यासेन कीर्तितं पठेत् जयित्येत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः ॐ नमः इति व्यास उवाच वासनात्वासुवस्य वासितं ते भुवनत्रयं सर्वभूतनिवासोऽपि वासुदेव नमोऽस्तु ते ॐ नमः इति पार्वत्युवाच पायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पंडितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम नाम वरानन ॐ नमः इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्ते सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्री सहस्रकोटियुगधारिण ॐ नमः इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूति ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जनः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे आर्ता विषण्णा शिथिलाश्च भीता घोरेष्व्याधिष्वर्तमानाः संकीर्तनारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि